श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। पासामलां देष्टामलक्ष्मीं नाशयाम्यहम्। अमूल्यं समृद्धिं च सर्वाणि ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। तद्वारां दुराधर्षां नित्यपुष्टां गरीषणीं ईश्वरीं सर्वभूतानां तामेहोपभये श्रियाम्। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। राममाभूतिं वाचा सत्यमधीमहि वसूनां रूपमन्यस्य मयि श्रीश्रीराम्यसान्। ॐ ह्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ ह्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। पद्मेन प्रजाभूता मयि सम्भवकर्षणा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। आकाशयन्तु सिद्धानि चिकलीतव समेते निजदेवी मातरं श्रियं वासय मे कुले। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। आक्रान्त्यकर्णीं पुष्टिं विकरां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। आग्राह्यकर्णीं वैष्णवीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। महाजातवेदो लक्ष्मीमठपदामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्वां विद्येयं पुरुषाणः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद। श्रीं ह्रीं श्रीं ॐ महालक्ष्म्यै नमः। यास्तुचेतयतो भूत्वा श्रीरामज्यमन्मः सूक्तां पञ्चदशं च श्रीकामः सततं जपेत्। ॐ श्रीं ह्रीं
प्रसीद श्रीं क्लीं श्रीं ॐ महालक्ष्मी नमः पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वानुकूले त्वत्पादं पद्ममयि सन्निधस्व पद्मानने पद्मऊलो पद्माक्षे पद्मसम्भवे तस्मै भजति पदमाक्षी येन सौख्यं ददाम्यहम् अक्षरायै गोदायै धनदायै